ं श्रीराघवेन्द्राष्टोत्तरशतनामावली ॐ श्रीराघवेन्द्राय नमः ॐ सकलप्रदात्रे नमः वों स्वभक्तपापाद्रिभेदनदृष्टिवज्राय नमः ॐ क्षमासुरेन्द्राय नमः ॐ हरिपादपङ्कजनिषेवनाल्लबद्धसमस्तसम्पदे नमः ॐ देवस्वभावाय नमः ॐ दिविजद्रुमाय नमः ॐ इष्टप्रदात्रे नमः ॐ भव्यस्वरूपाय नमः ॐ भवदुःखतूलसङ्गाग्निचर्याय नमः ॐ सुखधैर्यशालिने नमः ॐ समस्तदुष्टग्रहनिग्रहेशाय नमः वों दुर्यतयोपनसिन्धुसेतवे नमः वों निरन्तदोषाय नमः वों निरवज्रदेहाय नमः वों प्रत्यद्दिमुखत्वनिदासभाषाय नमः वों विद्वत्परिज्ञेयमहाविशेषाय नमः वों वाग्वैकरीनिर्जितभव्यशेषाय नमः ॐ सन्तानदात्रे नमः ॐ सम्पत्प्रदात्रे नमः वों परिशुद्धभक्तिज्ञानवाग्देहसुपाठवदात्रे नमः ॐ शरीरोत्तसमस्तदोषहन्त्रे नमः ॐ श्रीगुरुराघवेन्द्राय नमः ं पादोदकसञ्चयासु नदीजलस्नानपुण्यफलदायकाय नमः ॐ दुस्तापत्रय नमः ओं महावञ्जासु पुत्रादाय नमः ॐ व्यङ्ग्यस्वङ्गसमृद्धिदाय नमः ॐ ग्रहमहापापाय नमः ं दुरितकाननदावभूतस्वभक्तदर्शनाय नमः ॐ सर्वतन्त्रस्वतन्त्राय नमः ॐ श्रीमद्वमतवर्धनाय नमः वों विजयीन्द्रकरभोजत्तसुधीन्द्रवरपुत्रकाय नमः वों यतिराजाय नमः ॐ भयापहाय नमः ॐ भक्तिसुपुत्रायुर्यीपुण्यवर्धनाय नमः ॐ प्रतिवादिजय स्वान्तभेदचिह्नधराय नमः ॐ सर्वविद्याप्रवीणाय नमः ॐ समुपेक्षिताय नमः ॐ समुपेक्षितभावजाय नमः ॐ अपेक्षितप्रदात्रे नमः वों दया दाक्षिण्यवैराग्यवाक्पाटवमुकाङ्किताय नमः स्यापानुग्रह शापानुग्रहशक्ताय नमः क्षयादि अज्ञानविस्मृतिभ्रान्तिसंशयापस्मृतिक्षयादिदोषनाशकाय नमः ं श्रीराघवेन्द्राय इत्यष्टाक्षर जपेष्टार्धप्रदात्रे नमः ॐ आध्यात्मीयसमुद्भवकायजदोषहन्त्रे नमः ॐ सर्वपुमर्दप्रदात्रे नमः ॐ कालत्रय प्रार्थनाकर्त्रैः कामुष्मिक सर्वेष्ठप्रदात्रे नमः ॐ अगम्यमहिम्ने नमः ॐ महायशसे नमः वों, वों चन्द्राय नमः ॐ अनगाय नमः वो यथेशक्तिप्रदक्षिणकृत सर्वयात्राफलदात्रे नमः ॐ शिरोदारण सर्वतीर्थस्नानफलदातृ स्वबृन्दावनगतजलाय नमः ॐ ं नमस्कारमात्रसर्वाभीष्टदात्रे नमः ॐ वेद शास्त्रार्धज्ञानदात्रे नमः ॐ संसारसागरमग्नजनोद्धारकर्त्रे नमः ॐ कुष्ठादिरोगनिवर्तकाय नमः ॐ अन्धदिव्यदृष्टिदात्रे नमः ं याडमूकवाक्पतित्वप्रदात्रे नमः वों प्रदात्रे नमः वों पूर्णसम्पत्तिदात्रे नमः वों कुक्षिगतसर्वदोषग्ने नमः वों पङ्गुकञ्जसमीचीनावयवप्रदात्रे नमः वों, वों भूतप्रेतपिशाचादिपीडानाशाय नमः ं दीपसंयोजनपुत्रज्ञानदात्रे नमः वों सर्वाभीष्टदाय नमः ॐ राजचोरमहाव्याघ्रसर्वनक्रातिपीडनग्नाय नमः वों स्तोत्रपठनेष्टार्धसमुबुद्धिदाय नमः वों पूज्याय नमः ॐ राघवेन्द्राय नमः वों सत्यधर्मरताय नमः ॐ भजताङ्कल्पवृक्षाय नमः ॐ नमतां कामधेनवे नमः ॐ श्रीराममानसाय नमः ॐ द्रुतकाषाय वसनाय नमः ॐ तुलसीहारवक्षसे नमः वों विलसद्दण्डकमण्डलुविराजिताय नमः ॐ अवयज्ञानमुद्राक्षमाललोलकराम्बुजाय नमः वो योगीन्द्रवर्यपादाब्जाय नमः वों पापाद्रिपाटनवज्राय नमः वों क्षमासुरगणाधीशाय नमः वों हरिसेवालब्धसर्वसम्पदे नमः वों तत्त्वप्रदर्शकाय नमः वं इष्टप्रदानकल्पद्रुमाय नमः वों श्रुत्यर्धबोधकाय नमः ॐ भव्यस्वरूपाय नमः वं बहुवादिविजयिने नमः ॐ पुण्यवर्धनपादाब्जाभिषेकजलसञ्चयाय नमः ॐ जगद्गुरवे नमः ॐ सर्वशास्त्रविशारदाय नमः ॐ निखिलेन्द्रियदोषग्ने नमः वं अष्टाक्षरमसूदिताय नमः ॐ सर्वसौख्यकृते नमः वों प्राणदात्रे नमः वों वह्निस्थमालिकोद्धत्रे नमः वों समग्रटीका व्याख्यात्रे नमः वों सुधापरिमलोद्धत्रे नमः वों वुपनिषदद् कृदर्गवें उपनिषदद्ध नमः वों मन्त्रालयनिवासिने नमः ॐ न्यायमुक्तावली न्यायमुक्तावलीकर्त्रे नमः ॐ चन्द्रिकाव्याख्याकर्त्रे नमः ॐ गीतार्थसङ्ग्रहकृते नमः ॐ गुरुसार्वभौमाय नमः वों श्रीमूलरामाचक श्रीराघवेन्द्रयतीन्द्राय नमः